नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदी मध्ये अचसन्धि हल्सन्धि प्रकरणं समाप्य अधुना विसर्गसन्धिम् अपि समाप्तिं यास्यति एव। अन्तिमं प्रकरणं नाम प्रकारं वयं पश्यन्तः स्मः। तत्र रकारस्य विसर्गः भवति। रकारस्य विसर्गकरणात् प्राक् तत्र प्रकारत्रयम् अस्माभिः दृष्टाः। सकारस्य ऋत्वं भूत्वा रकारस्य स्थाने उकारादेशः भवति। अतोरोरप्लुतादप्लुते हसि च इति सूत्रद्वयं तत्र प्रवर्तते। ततः रकारस्य एव यकारादेशः भवति। तस्य कृते अपि भो भगो अघो अपूर्वस्य योषे इति सूत्रम् अस्माभिः पठितं। ततः तस्य यकारस्य लोपः क्रियते। लोपः शाकल्यस्य ओतोगार्ग्यस्य अथवा हलि सर्वेषां मते हल् परे सति हल् निमित्तं परे सति परनिमित्तं परे सति तत्र किं भवति? लोपः भवति, यकारस्य लोपः इति एतावता अस्माभिः पठितं। ततः एकं विशिष्टं सूत्रं रोः सुपि इति पठितं। तत्र तु अहन् शब्दसम्बन्धितं सूत्रं वर्तते। अहन् इति शब्दस्य पदान्तनकारस्य किं भवति? ऋत्वं भवति, रेफादेशः भवति, ऋत्वं न रेफादेशः भवति इति उक्तम्। अधुना एकं कार्यं तु इतोपि अवशिष्टमेव अत्र। रेफसम्बन्धिकार्यं वर्तते। किं भवति तत् पश्यामः एकवारं। रकारस्य लोपः भवति, तत् प्रथमं कार्यं। ततः लोपं कृत्वा तत्र दीर्घश्च भवति। तस्मिन् विषये अधुना अग्रिमं सूत्रम् अस्माभिः पठ्यते। पश्यन्तु, रोरि इति सूत्रम्। अत्र सूत्रं दृष्ट्वा अर्थं कर्तुं शक्यते वा? सरलं वर्तते। भवन्तः अधुना अवगच्छेयुः कथम् अर्थः करणीयः इति वर्तते। रः इति पदं विसर्गस्य उकार ओ इति अभूत्, किन्तु तत् प्रथमान्तम् अस्ति उत षष्ठ्यन्तम् अस्ति, तद् ज्ञातव्यं भवति। ततः अग्रिमं पदं रि इति पदं सप्तम्यन्तं पदं वर्तते। अस्तु, सप्तम्यन्तं नाम तस्य अर्थः कथं? रः इति षष्ठ्यन्तं, रि इति सप्तम्यन्तं। पदद्वयं तत्र वर्तते सूत्रे। षष्ठी इत्यस्य कः अर्थः? स्थानि। रि इत्यस्य निमित्तं खलु। अधुना अस्य अर्थः भवन्तः यदा कुर्वन्ति तदा किं वदन्ति? रकारस्य किं भवति? कोऽपि आदेशः भवितुम् अर्हति। तत् कथम् अवगन्तव्यम्? अनुवृत्त्या अवगन्तव्यम्। किं किं भवितुम् अर्हति इति कृत्वा तत्र गतसूत्राणि द्रष्टव्यानि भवन्ति। उदाहरणं, लोपः इति उक्तं। कस्य लोपः? रः इति उक्तं। रः इत्यस्य कः अर्थः? रेफस्य। रः नाम रेफस्य अथवा रकारस्य इति वक्तुं शक्यते। रकारस्य किं? रेफे परे सति। रि इत्यस्य अयम् अर्थः, रेफे परे सति। लोपः इति पदं गतसूत्रात् आनीतं। कुतः आनीतं पश्यन्तु। पदस्य इति अधिकारः पूर्वत्र सिद्धम् इत्यस्य अधिकारे ढोढे लोपः इति एकं सूत्रं वर्तते। अस्यापि सूत्रस्य अर्थः कः? कथं भवितुम् अर्हति? ढः इति षष्ट्यन्तं पदं, ढे इति सप्तम्यन्तं पदं, लोपः इति प्रथमान्तं पदं। कथम् अर्थः भवितुम् अर्हति अस्य? ढकारस्य ढकारे परे सति लोपादेशः भवति। एकस्मात् ढकारात् अपरः ढकारः अग्रे आगच्छति चेत् पूर्वढकारस्य लोपः करणीयः इति एव अर्थः।
इत्यस्मात् सूत्रात् लोपः इति पदम् अस्मिन् सूत्रार्थे अपि अथवा सूत्रे अपि अनुवर्तते। अनुवृत्त्या लोपः इति पदम् अत्र स्वीक्रियते। कुतः आगच्छति चेत् इत्यस्मात् सूत्रात्। अत्र क्रमाङ्कः मया किञ्चित् सम्यगेव 8316 खलु। एकवारं पश्यामि अहं। घोडे लोप इत्यस्य अष्टाध्यायी कुत्र वर्तते आनेतव्य। अनन्तरम् अहम् एकवारं दृष्ट्वा वदिष्यामि। तृतीयः अध्यायः वर्तते इति स्मरामि अहं। ततः लोपः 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 इति पदम् अनुवर्तते। अस्तु, उदाहरणं पश्यामः। अस्य सरलं वर्तते। रः इत्यस्य रेफस्य इति अर्थः रि इत्यस्य रेफे परे सति अथवा रकारे परे सति इति वक्तुं शक्यते। रोः केवलरेफस्य उभयोः अनेन सूत्रेण लोपः। रकारस्य लोपः अनेन सूत्रेण भवति इति अर्थः। अस्तु, उदाहरणं पुनर् इति अव्ययपदं। तस्मात् रमते इति धातुः आगच्छति। तस्य रकारस्य किं करणीयम् अधुना? पुनर् इत्यत्र विसर्ग इत्यादिकं किमपि न भवितुम् अर्हति। तत्र पुनर् इत्यत्र रकारस्य रकार एव अवशिष्यते। तदा किं करणीयं? यदि रकारस्य पुरतः यदि अपरः रकारः आगच्छति चेत् तस्य पूर्वरकारस्य लोपः कर्तव्यः इति अर्थः। सरलं खलु। लोपः क्रियते चेत् किम् अवशिष्यते? पुनः रमते इति अवशिष्यते। पुनः रमते। अधुना एतद् एव कार्यं न। यदा लोपः क्रियते ततः रकारात् प्राक् कः वर्णः विद्यते तद् द्रष्टव्यं भवति। रकारात् प्राक् कः वर्णः अस्ति? नकार उत्तर अकारः। वर्णः नाम स्वरः अपि द्रष्टव्यः। अकारः वर्तते। अस्तु, पुनः इत्यत्र नकार उत्तर अकारः अस्ति। अधुना तस्य यदि सः वर्णः रस्वः भवति, रस्वः स्वरः भवति। कः रस्वः? either there should be akara, ikara or ukara. That is going to be changed into dirgha. So there is a sutra. Let's see that. ध्रलोपे पूर्वस्य दीर्घो नः इति। ध्रलोपे पूर्वस्य दीर्घो अथवा दीर्घः अनः। कस्य दीर्घः? अनः दीर्घः। कीदृशस्य अनः? पूर्वस्य अनः। किन्तु कदा? ढ्रलोपे परे सति। ढ्रलोप नाम किं? ढकारे लोपे सति, ढलोपे सति अथवा रलोपे सति इति उभयता कर्तुं शक्यते। ढोडे लोप इत्यनेन ढकारस्य लोपः कृतः, रोरि इति सूत्रेण रकारस्य लोपः कृतः इति कृत्वा ढ्र इति रूपं तैः कृतं। ढ प्लस् र इट् बिकम्स् ढ्र। ढ्रलोपे सति पूर्वस्य दीर्घः भवति। पूर्वस्य कस्य? अनः दीर्घः भवति इति अर्थः। पश्यन्तु, ढ रेफयोः लकारस्य रकारस्य इति अर्थः ज्ञातव्यः। लोपनिमित्तयोः लोपं निमित्तीकृत्य पूर्वविद्यमानः यः अण् पूर्वस्य अणः किं करणीयं? दीर्घः करणीयः। उदाहरणं पश्यन्तु, अवगमनं भविष्यति। अण् अस्य अर्थः ज्ञातव्यः। अण् उभयता आगच्छति, किन्तु अत्र अण् इति पदेन पूर्व एव अण् स्वीकर्तव्यः। अ इ उ, न तु ऐवन् ऋलिक् एवङ् एव शैवरट् लन्। सः अण् स एकदा एव स्वीक्रियते। कदा? संज्ञाप्रकरणं पठितं। संज्ञाप्रकरणस्य तत्र अनुदितसवर्णस्य चा प्रत्ययः, तत्र यः अण् उच्यते तत्र एव परनकारेण ग्राह्यः भवति। तत्र सर्वत्र ऐ उन् ऋलिक् ए ओङ् ऐ औच् हैवरट् लन् इति यावत् तत्र उपयोगः, तस्मिन् एव सूत्रे तस्य उपयोगः। अन्यत्र सर्वत्र कुत्रापि अन् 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 वर्तते, तत्र ऐ उन् इत्यस्य एव अर्थः स्वीकर्तव्यः। तस्य कृते एतत् एकम् उदाहरणं चेत् अन् इति कथनेन अ इ उ एतेषां ग्रहणं भवति। तेषां किं करणीयं? दीर्घादेशः कर्तव्यः। दीर्घादेशः नाम किं? तेषाम् उच्चारणकालः कथं भविष्यति? द्विमात्रिकः भविष्यति। द्विमात्राकालिकः आ
अकारः आकारे, इकारः ईकारे, उकारः ऊकारे परिवर्तयिष्यति। एवम् अधुना पश्यन्तु, पुनर्रमति इत्यस्य रकारस्य रोरि इति सूत्रेण लोपः कृतः, अवशिष्यते पुनरमति। अधुना तं लोपं निमित्तीकृत्य कस्य लोपः अभूत्? रकारस्य लोपः अभूत्। तं लोपं निमित्तीकृत्य ढकारस्य निमित्तं कृत्वा अथवा रेफ इत्यस्य निमित्तं कृत्वा तस्मात् प्राक् विद्यमानः पूर्वविद्यमानः यः अण्, अत्र अण् कः वर्तते? अकारः। अतः अन् किं भविष्यति? दीर्घः भवति। पुनारमते इति अन्तिमं रूपं लभते। सरलं खलु? यत्र यत्र रोरिसूत्रं भवति तत्र तत्र अस्य प्रवृत्तिः भवति एव। यत्र यत्र ढोढे लोपः इति सूत्रं प्रवर्तते तत्र तत्र अस्य अपि प्रवृत्तिः। ढ्रलोपे पूर्वस्य दीर्घोणः, साइमल्टेनियसली यू कैन से, और ढ्रलोपस्य उपयोगः भवति एव, करणीयम् एव भवति। पुनारमते इति एकम् उदाहरणम्। अन्यद् उदाहरणम्, अधुना अण् इत्यत्र वर्णत्रयमस्ति, अ इ उ। अधुना उकारस्य कृते उदाहरणं दीयते, शम्भुर्राजते। शम्भुर्राजते, अत्र किं करणीयं? रोरि इति सूत्रेण रकारे परे सति रेफस्य अथवा रकारस्य लोपः कर्तव्यः। चेत् शम्भुराजते इति रूपं जातं, शम्भुराजते इति द्वितीयं रूपम्। अधुना किम् उच्यते अनेन सूत्रेण? ढ्रलोपे पूर्वस्य दीर्घोणः, ढ लोपनिमित्तीकृत्य अथवा रेफलोप निमित्तीकृत्य पूर्वत्र विद्यमानः यः अण्, अत्र अण् मध्ये कः उपस्थितः अस्ति? अधुना उकारः। सः उकारः किं भविष्यति? दीर्घः भविष्यति। चेत् रोरि इत्यनेन लोपः भवति, अनेन दीर्घः भवति, अनेन सूत्रेण दीर्घः भवति, तावदेव। शम्भुराजते इति रूपम्। अस्तु, तत्र अन्यदपि एकम्, इकारस्य कृते हरिरम्य इति अपि उदाहरणं तत्र भवति। अ इ उ, अकारस्य पुनारमते, इकारस्य हरिरम्य, तथा उकारस्य शम्भुराजते इति उदाहरणत्रयं तत्र भवितुम् अर्हन्ति। अस्तु, अधुना दलकृत्यं। दलकृत्यमध्ये मया अत्र पुनः अण् इति लेखितव्यं, लेखनीयम्। अणः सूत्रार्थे ढ्रलोपे पूर्वस्य दीर्घोणः इति उक्तम्। तत्र अण् इति पदं किमर्थं स्थाप्यते इति तैः उच्यते इति पूर्वपक्ष इति वक्तुं शक्यते। वस्तुतः पूर्वपक्षः अपि नास्ति, ते एव प्रश्नम् उत्थापयन्ति, ते एव तेषाम् उत्तरं यच्छन्ति। अणः किम् इति प्रश्नः। भवन्तः सूत्रमध्ये एवं वदन्ति, ढ्रलोपे अथवा ढ्रलोपे पूर्वस्य दीर्घोणः, अत्र अणः इति पदं किमर्थं स्थाप्यते? किमर्थं भवन्तः अकः इति न वदन्ति, अचः इति न वदन्ति इति प्रश्नः। तत्र भवितुम् अर्हति खलु, अच अपि भवितुम् अर्हति, अक् अपि प्रत्ययः भवितुम् अर्हति, अथवा अश् इति इत्यादिकं सर्वं भवितुम् अर्हन्ति। किमर्थम् अण् एव उच्यते इति चेत् ते वदन्ति, यदि वयम् अण् इति न वदामः चेत् समस्या भवति। का समस्या? अस्माभिः तृडः वृडः इति रूपं साधनीयम् अस्ति। अपेक्षितं रूपम् अस्ति तृडः, ततः वृडः। तृः इति धातुः वर्तते, तस्य क्तप्रत्ययान्तरूपं तृडः इति भवति। वृह इति धातुः ढकार तत्र क्त प्रत्ययं कृत्वा वृडः इति रूपं तेन जायते। अस्तु, यदि अस्मिन् सूत्रे ढ्रलोपे पूर्वस्य दीर्घोणः इत्यत्र अण् इति न उच्यते चेत् किं भविष्यति? सूत्रार्थः एवमेव, ढ्रलोपे पूर्वस्य दीर्घः इति भवति। नाम किम्? उदाहरणं पश्यन्तु, अत्र न लिखितं मया, स्थानाभावः वर्तते। एवम् अवगच्छन्तु, अत्र तृढ् प्लस् ढकारः अस्ति इति चिन्तयन्तु, तृढ् प्लस् ढकारः। तत्र ढ्रलोपे ढोढे लोपः अनेन एकेन सूत्रेण
पूर्वढकारस्य लोपः कृतः। अधुना स्थितिः वर्तते तृ प्लस् ढ, तृ प्लस् ढ। यदि अत्र अस्मिन् सूत्रे अणः इत्यस्य पाठः न क्रियते चेत् किम् उच्यते? ढ्रलोपे पूर्वस्य दीर्घः। नाम अत्र यः विद्यमानः ढकारस्य लोपः कृतः तं लोपं निमित्तीकृत्य पूर्वस्य, पूर्वः अन् भवेदेव इति न उच्यते चेत् पूर्वस्य किं भवति? दीर्घः भवति। नाम अत्र विद्यमानः ऋकारः अपि दीर्घताम् आप्नोति। तेन तृढः इति अनिष्टं रूपं जायते। तद् अनिष्टरूपवारणाय तैः स्पेसिफिक्तया उक्तम् अ इ उ। अन् इति कथनेन अकारस्य एव ग्रहणम्, इकारस्य एव ग्रहणम्, उकारस्य एव ग्रहणम्, ऋकारस्य ग्रहणं न भवति इति अर्थः। ऋकारस्य ग्रहणं नास्ति इति कृत्वा अत्र ऋकारस्य दीर्घादेशः न। कस्मात् दीर्घादेशः न? ततः अण् इत्यस्य अभावः वर्तते। चेत् ढकारस्य यस्य लोपः कृतः तस्मात् प्राक् के वर्णाः आवश्यकतया भवेयुः? अकारः भवेत्, इकारः, ह्रस्व इकारः, अकारः, इकारः, उकारः भवेत्। एतेषां वर्णानाम् अभावे यत् पदम् अवशिष्यते तत्र दीर्घादेशः न। उदाहरणार्थं तृडः, वृडः। सिंपल है, इसमें कुछ डाउट है तो पूछिएगा, नहीं तो आगे चलते हैं। जरा आधीची स्लाइड दाखवल का, जरा स्क्रीनशॉट घ्यायचा होता। रोरी रोरी अस्तु। अधुना एकं पुनः अपरम् उदाहरणं। मनस् रथः, मनस् रथः। अत्र तु अस्माभिः स्टेप् अवगम्यन्ते, अधुना सोपानानि अवगम्यन्ते। सकारस्य किं क्रियते? पदान्त विद्यमानस्य यः सकारः, पदान्ते विद्यमानः यः सकारः तस्य ऋत्वं क्रियते। केन सूत्रेण? ससजुषोरुः। तेन किं भवति? मनर् रथः। अधुना मनर्रथः इत्यत्र हसि च इति अपि सूत्रस्य प्रवृत्तिरस्ति, रोरि इत्यस्यापि प्राप्तिः वर्तते। चेत् अधुना हसि च प्रथमतया कर्तव्यम् उत रोरि प्रथमतया कर्तव्यम् इति समस्या। युगपत् सूत्राणि प्राप्नुवन्ति। अत्र हसि च अपि प्राप्नोति, रोरि अपि प्राप्नोति। यदि तादृक् सूत्रमध्ये कान्फ्लिक्ट् भवति चेत् का व्यवस्था? यदा यदा समस्या भवति तदा तदा समस्या निवारणाय महर्षिपाणिनिना परिभाषा निर्मिता। अत्रापि अधुना एकं परिभाषासूत्रम् आगच्छति, तस्मिन् विषये पश्यामः। एतत्तु अस्माभिः कृतमेव, अस्य आवर्तनम् अधुना मास्तु, अन्ते करिष्यामः। विप्रतिषेधे परं कार्यम् इति परिभाषा। This is very important concept in Vyakaranam. So whenever there is a conflict between two sutras which are equally तुल्यबल, यत्र कुत्रापि तुल्यबल विरोधः वर्तते तत्र तत्र किं कर्तव्यं? परं कार्यं कर्तव्यम्। अधुना अस्य विषये किञ्चित् बोधयामि, ततः पुनः सूत्रार्थं प्रति अथवा उदाहरणं प्रति आगच्छामः। पश्यन्तु। तुल्यबलः नाम किं तद् अवगन्तव्यं। परिभाषासूत्रं वर्तते विप्रतिषेधे परं कार्यं। विप्रतिषेधः नाम किं तद् अवगन्तव्यं, तेन स्पष्टता आगमिष्यति। विप्रतिषेधः नाम किं? तुल्यबलः। विप्रतिषेधः नाम समान स्ट्रेंथ, ताकत, दोनों की ताकत सेम सेम हो, उसको बोलते तुल्य बल, है कि नहीं? जैसे कि दुर्योधन भीम दोनों इक्वली एकदम स्ट्रांग है, तो उन दोनों का विरोध है। तो जब भी दुर्योधन युद्ध करना चाहता है वो अर्जुन को नहीं चुनता, वो युधिष्ठिर को भी नहीं चुनता, नकुल देव सहदेव तो दूर का विषय है। तो जब भी युद्ध करना चाहता है वो भीम से ही करता है। क्यों? युद्ध हमेशा तुल्य बल वाले लोगों के साथ ही होना चाहिए। मरे हुए सांप को मारने में क्या अर्थ है कि नहीं? वैसे ही
तो यहाँ अभी जहाँ जहाँ तुल्य बल है उसको क्या बोलते हैं, दूसरा शब्द दिया उन्होंने, विप्रतिषेध। तो विप्रतिषेध का अर्थ क्या है, दोनों का बल समान होना। अभी सूत्रों का भी बल समान होता है क्या? हाँ होता है, अभी देखते हैं कैसे होता है। अंशद्वयं ज्ञातव्यं तुल्यबलः किम् अथवा परम कार्यं किम्, तस्य अर्थः अधुना अवगमिष्यते। तुल्यं नाम समानं, बलं नाम शक्तिः, द्वयोः शक्तिः समाना, तुल्यबलः, इक्वल स्ट्रेंथ ऑफ बोथ सूत्रस। फॉर एग्जांपल लेट्स सी, तुल्यबल विरोधः इत्यस्य लक्षणं क्रियते अन्यत्र अन्यत्र लब्ध अवकाशयोः एकत्रः प्राप्ति। एक सूत्र को किसी और जगह पे अवसर मिला है, दूसरे सूत्रों को किसी और जगह पे कार्य करने के लिए स्थान मिला है। दोनों को हर एक सूत्र को, मतलब इन दोनों सूत्रों को अलग अलग जगहों पे काम करने के लिए चांस मिला है। लेकिन कभी कभी ऐसा भी प्रसंग आ जाता है दोनों एक जगह पे युगपत प्राप्त हो जाते हैं। हाँ, उन सूत्रों को बोलते हैं तुल्य बल विरोध। मतलब अपना अपना कार्य वो तो करते रहते हैं, लेकिन कभी कभी ऐसा प्रसंग आ जाता है दोनों सूत्र एक जगह पे आ जाते हैं। जैसे कि दो पार्टियां लो, एक पार्टी अपने प्रदेश में काम करती है, दूसरा दूसरी जगह पे, लेकिन कभी कभी दोनों एक साथ भी आ जाते हैं, तो वहां विरोध होने लग जाता है। तो उस समय क्या करना चाहिए? पाणिनि जो बोलते विप्रतिषेधे परम कार्यम। अभी परम इस शब्द का थोड़ा सा अर्थ समझ लीजिएगा। परम मतलब क्या? अष्टाध्यायी जो क्रम है, अष्टाध्यायी क्रम के अनुसार पहले अध्याय का पहला पाद का पहला जो सूत्र होता है वो पूर्व वाला होता है। उसके बाद आने वाले जितने भी सूत्र हो जाते हैं ना, आते हैं ना, वो पर सूत्र कहे जाते हैं। जैसे कि पहले अध्याय का पहले पाद का दूसरा जो सूत्र होगा वो पर सूत्र कहा जाएगा। किसकी दृष्टि से? पहले सूत्र की दृष्टि से। वैसे ही अगले वाले सूत्र समझ लेने हैं। मतलब पहले अध्याय की दृष्टि से दूसरा अध्याय पर है, दूसरे अध्याय की दृष्टि से तीसरा अध्याय पर है। वैसे ही पहले पाद की दृष्टि से दूसरा पाद पर है, वैसे पहले सूत्र की दृष्टि से दूसरा सूत्र क्या है? पर है। वैसा समझ लेना है। अभी थोड़ा सा और ज्यादा डीप में जाते हैं हम। एक सूत्र है सुपीच। ये जब सुबंत प्रकरण हम कभी पढ़ेंगे, संधि प्रकरण के बाद ही आता है, लेकिन थोड़ा गैप लेकर के हम पढ़ेंगे, ठीक है। वहां एक सूत्र आता है सुपीच। सुप ऐसे प्रत्यय आते हैं, है ना, 21 प्रत्यय रहते हैं जो शब्दों के साथ जुड़ते हैं। सुपीच सूत्रार्थ एवं अस्ति ययादि सुप प्रत्यय परे सति दीर्घः भवति। ययादि सुप प्रत्यय परे सति दीर्घ उदाहरणेन ज्ञायते। राम प्लस भ्याम इति स्थितिः। राम प्लस भ्याम, भ्याम प्रत्यय आगच्छति तृतीया चतुर्थी पंचमी विभक्तेः भ्याम प्रत्यय वर्तते द्विवचनस्य। अस्तु, अधुना स्थितिः कथं? राम प्लस भ्याम। अत्र सुपिच इति सूत्रेण किं करणीयं? दीर्घः कर्तव्यः। किन्तु कदा? निमित्तं किम् अस्ति? ययादि सुप् प्रत्यय परे सति। सुप् प्रत्यय तो अस्ति एव, किन्तु कीदृशः सुप्? ययादि। ययादि नाम किं? यय प्रत्याहार। यवरट् लण् यमङ्गणनं जभय घड़दश किमासीत्, क्षम्यताम्। हैवरट् लण् यमङ्गणनं जभय घड़दश जवगड़दश खपचटत चटतौ कपये इति यावत् ये वर्णाः भवन्ति ते ययादि प्रत्ययाः। अस्तु, भकारः यय प्रत्याहारे आगच्छति वा? आगच्छति। नाम किम्? अयं भ्याम प्रत्यय सुप्रत्यय तो अस्ति एव, किन्तु सुप्रत्ययत्वे अपि तत्र ययादित्वं स्यात्। ययादित्वम् अस्ति। आदौ कः? ययादि मध्यस्थः ययादिस्थः भकारः अस्ति। तं निमित्तीकृत्य सुप्रत्ययं ययादि सुप्रत्ययं निमित्तीकृत्य पूर्व यः अकारः तस्य दीर्घः, पूर्ववर्णस्य दीर्घः भवति। तेन रामाभ्याम् इति रूपं जायते। अस्तु, इदं सूत्रं स्पष्टं। सूत्र क्रमांकः कः? 7th अध्याय 2nd पाद 10102। राइट नाउ अपरं सूत्रम् अहं बोधयामि। बहुवचने झल्लेत् इदं सूत्रम्। अस्य कः अर्थः? बहुवचने जलादिषु प्रत्यये परे सति एत्वं भवति। सरलं वर्तते, बहु सरलं। राम प्लस सु,
सु इति प्रत्यय सु औचस अम औचस टाभ्याम बिस गेभ्याम बेस गसिम्भ्याभ्यस ngस ओस आम ngि ओस सुप इति सप्तम्यंत बहुवचनस्य सुप प्रत्यय भवति सकार सहितम, न तो शु, डायरेक्ट शकार नहीं आता वहां, ठीक है। तो सु आ गया। अभी सु प्रत्यय परे सति तत्र इदं सूत्रं प्रवर्तते किं बहुवचने झल्लेत् झलि एत् भवेत्। एत् नाम किम् एकारादेशः भवेत् इति अर्थः। कदा बहुवचने परे सति, किंतु कीदृशः बहुवचनं झलि, जिसके आदि में झल प्रत्याहारस्थ कोई वर्ण हो, ऐसा वाला बहुवचन का प्रत्यय आगे आने पर वहां क्या हो जाता है, पूर्व वाले स्वर को एत्व हो जाता है, पूर्व वाले पद को एत्व हो जाता है। जैसे कि राम शब्द है, राम शब्द के बाद सु प्रत्यय आया बहुवचन का, सप्तमी का बहुवचन होता है सुप, सु प्रत्यय आया, बहुवचन तो है लेकिन झल है क्या वो भी देखना है। झल मतलब वर्ण, झभय घड़दश खपच सर सकार आ गया वहां, है ना। तो झल भी है, सुप भी है, बहुवचन भी है। तो ये सूत्र क्या बोलता है, पहला वाला जो वर्ण ना उसको क्या कर दो आप, एत्वम कर दो, तो रामे ऐसा बन जाएगा, रामेसु। रामेसु बनने के बाद वह आदेश प्रत्यय हो सूत्रेण मूर्धन्य शकार भवति सकारस्य, रामेषु इति रूपं जायते। अधुना किम् अभूत्, सुपि च इत्यस्य कृते अवसरः अस्ति कार्यकर्तुं द्विवचने। बहुवचने झल्यति इति सूत्रं कुत्र कार्यं करोति, बहुवचने करोति। नाम अस्य कृते अत्र अवकाशः अस्ति, बहुवचने झल्यति इत्यस्य कृते बहुवचने अवकाशः अस्ति। अन्यत्र अन्यत्र लब्ध अवकाशः, किंतु युगपत् प्राप्ति यत्र भवति सह तुल्य बल विरोधः। अभी ये यदि भिन्न भिन्न जगह पे काम कर रहे हैं ना तो उनका तुल्य बल नहीं है, मतलब उनका विरोध नहीं है। बल तो है उनके पास लेकिन उनमें विरोध नहीं है। लेकिन ये दोनों सूत्र एक ही किसी प्रदेश में आ जाए तब उसको बोलते हैं तुल्य बल विरोध। अभी देखते हैं सुपिच, ये जो सूत्र है ना, ये राम प्लस सु यहां कभी काम नहीं करता। क्यों, क्योंकि यहां सुप्रत्यय है लेकिन ययादि है क्या वो भी देखना होता है। ययादि है क्या, सु में य कहने से वहां कपय तक ही ग्रहण करना चाहिए, कपय। उसके बाद अवशिष्ट कौन से रहते, श श स, तो उसका ग्रहण वहां नहीं होगा। मतलब इसकी प्राप्ति यहां होती है क्या, नहीं होती। अभी ये वाले सूत्र की यहां प्राप्ति होती है क्या वो देखते हैं। रामाभ्याम यहां प्राप्ति होगी क्या इस सूत्र की, नहीं होगी। क्यों, क्या कहा है, बहुवचने, यहां तो बहुवचन है ही नहीं। तो यहां यय नहीं हो, नहीं यय प्रत्याहार नहीं है, यय प्रत्याहार का ययादि सुप नहीं है, इसलिए सुपिच इस सूत्र की प्रवृत्ति यहां नहीं होगी। बहुवचने झल्यत सूत्र की प्रवृत्ति यहां नहीं होगी। क्यों, वहां बहुवचनम नहीं है। ठीक है, मतलब क्या, दोनों को अलग अलग जगहों पे काम करने के लिए समय मिला, अवकाश मिला, स्थान मिला। ठीक है, अभी ऐसा एक उदाहरण हमें ढूंढना है जहां दोनों की युगपत प्राप्ति हो जाए। उदाहरण क्या है देखते हैं। राम प्लस भ्यस, ऐसा उदाहरण है। राम प्लस भ्यस, सु औजस अम औक्षस टाभ्याम भ्यस, टाभ्याम भ्यस, टाभ्याम भिस, ngसिभ्याम भ्यस। चतुर्थी और पंचमी का बहुवचनांत प्रत्यय होता है भ्यस। ठीक है, बहुवचन का। अभी यहां सुपिच सूत्र की प्रवृत्ति यहां होती है क्या, एक बार देखिएगा, जरा अर्थ करके देखिएगा। ययादौ सुप प्रत्यय परे सति दीर्घः भवति, तो यहां ययादि प्रत्यय है क्या वो देखना है आपको। सुप तो है ही, ययादि है क्या, है। ठीक है, बहुवचने झल्यत की प्रवृत्ति होगी क्या, बहुवचन भी है, झल भी है कि नहीं। भ्य ये ययादि प्रत्याहार में भी आता है, जल प्रत्याहार में भी आ जाता है। मतलब क्या, इस उदाहरण में सुपिच सूत्र की भी प्रवृत्ति होने लगी, बहुवचने झल्यत की भी प्रवृत्ति होने लगी। मतलब क्या हो गया, तुल्य बल विरोध हो गया। दो समान बल वाले सूत्र काम करने के लिए आ गए। अभी इन दोनों में से क्या करना चाहिए, ऐसा प्रश्न आता है। तो उस समय क्या बोलते हैं, तुल्य बल विरोधे सति
अथवा विप्रतिषेधे सति परम कार्यम कर्तव्यम। परम कार्य मतलब अभी इन दोनों में से पर वाला सूत्र कौन सा होगा? 103 बहुवचन है। बहुवचन है जल। बहुवचने जल्य। तो उसी सूत्र से हम क्या कर देंगे, वहां एत्व कर देंगे। इतना ही, ठीक है। ये तुल्य बल समझाने के लिए इतना सारा प्रपंच खड़ा किया है कि नहीं। अभी इसका सारा निवारण करके हमारा सूत्र आज उदाहरण आ जाएगा मनोरथ। उसमें क्या हो जाएगा, मनोरथ सूत्र में है क्या, मैं यहाँ दिया है क्या, वही परिभाषा का अर्थ क्या है, तुल्य बल विरोधे सति परम कार्यम कर्तव्यम। अर्थः कः, पूर्वत्र असिद्धम रोरि इत्यस्य असिद्धत्वात् उत्वमेव करणीयम। नाम किम, हसि च इति सूत्रम तत्र द्रष्टव्यम, तस्य क्रमांकः द्रष्टव्यः। तस्यापि असिद्धत्वात् पुनः तत्र उत्वम एव भवति इति अर्थः। तेन किं, रोरि इति अपि प्राप्तमासीत्, हसि च इति अपि प्राप्तमासीत्। तत्र रोरि इति परम सूत्रम वर्तते, किंतु तस्य असिद्धत्वात् तत्र उकार एव भवति। उत्वम भवति चेत् मनोरथ इति रूपं सिद्ध्यति। मनोरथः इति रूपम् अनेन जायते। अधुना अत्र यदि किमपि प्रष्टव्यं वर्तते चेत् पृच्छन्तु, नो चेत् अग्रिमं स्वीकरोमि वा? नास्ति समस्या, नास्ति प्रश्नः न सन्ति, न सन्ति चेत् समापयामः अत्रैव। So, sir, ro, re and ralope purvasya will pretty much work together. I mean, in conjunction with each other. ऐसा कभी नहीं होगा कि एक होगा और दूसरा नहीं होगा। नहीं होगा, ऐसा नहीं होता। रोरी, ढोढ़े लोपः, इनसे जब रकार का ढकार का लोप हो जाएगा, उसके बाद तुरंत ही ढलोपे पूर्वस्य दीर्घों आ जाएगा। तो कभी कभी ऐसा भी स्थान आ जाता है जहां ऑलरेडी दीर्घ वाला रहता है, अन तो दीर्घ रहता है, लेकिन वहां भी इस सूत्र की प्रवृत्ति, वहां बोलते हैं पर्जन्यवत। मतलब क्या, समुद्र में भी बारिश होती है ना, वैसे पर्जन्यवत सूत्र की प्रवृत्ति हो जाती है। बाकी जगहों पे पानी पड़े तो ठीक है, समुद्र में भी पानी पड़ता है ना, पड़ता ही है, वहां तो जल की जरूरत नहीं तो भी पड़ता है। वैसे सूत्र की प्रवृत्ति सारी जगह पे होती है। तो जहां ऑलरेडी दीर्घ है वहां दीर्घ फिर बोल देने से कुछ मतलब फायदा नहीं है, लेकिन प्रवृत्ति होती है सूत्र की। ठीक है, तो आगे के 2 सूत्र अभी बचते हैं, वो हमारे 5 मिनट में तो समाप्त होने वाले नहीं है, तो अगली कक्षा में हम लेंगे उसको। तब तक बाकी का चिंतन करते हैं अभी। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। हरि ओम।